नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवा यावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ न्याम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च। लघुसिद्धान्तकौमुद्याः तृतीयः अध्यायः अस्माभिः अधीतः। प्रथमाध्याये संज्ञाप्रकरणस्य पूर्वार्धः दृष्टः, यत्र व्याकरणशास्त्रस्य परिचयः, ग्रन्थस्य ग्रन्थकर्तुः परिचयः, माहेश्वरसूत्राणि, इत् संज्ञा स्वरविभागश्च अस्माभिः ज्ञातः। द्वितीयाध्याये संज्ञाप्रकरणस्य उत्तरार्धं दृष्टवन्तः, यत्र वर्णानां स्थानानि आभ्यन्तरप्रयत्नाः बाह्यप्रयत्नाः ज्ञाताः। तेषाम् आधारेण सवर्णसंज्ञा कथं भवति, सवर्णग्रहणं कथं भवति इति ज्ञातवन्तः। संयोगः, संहिता, पदम् एतासां संज्ञानाम् अर्थमपि ज्ञातवन्तः। अधुना तृतीयाध्यायः समाप्तः अस्ति। अत्र किं किम् अधीतम् अस्माभिः इति चेत्, आदौ संहिता सन्धिः, अनयोः कः भेदः, सन्धिकार्याणि कानि इति ज्ञातवन्तः। तत्र संहिता सन्धिः सन्धिकार्यम् इति पदत्रयं भवति। संहिता परस्सन्निकर्षः, वर्णानाम् उच्चारणे अत्यन्तं सामीप्यम् एव संहिता इत्युच्यते। सा संहिता एकपदे नित्या भवति, धातु उपसर्गयोः मध्ये नित्या भवति, समासे नित्या भवति। कः अर्थः? सर्वाणि सन्धिसूत्राणि संहितायाम् इति अधिकारे विधीयन्ते। संहितायां सत्यां यदि सन्धेः अवकाशः अस्ति तर्हि सन्धिः भवति इत्यर्थः। वाक्ये तु सा विवक्षाम् अपेक्षते। यदा वाक्ये पृथक् पृथक् सुबन्तानि तिङन्तानि वा भवन्ति तत्र संहिता विवक्षानुगुणं भवति। अर्थात् अस्माकम् इच्छा अस्ति चेत् संहिता अस्ति इति मत्वा सन्धिकार्यं कर्तुं शक्यते, नो चेत् संहिता नास्ति इति मत्वा सन्धिकार्यम् अकृत्वा प्रयोगः कर्तुं शक्यते। सन्धिः संहितायां सत्यां वर्णविकारः सन्धिः इत्युच्यते। तच्च वर्णकार्यं भवति, न तु पदकार्यम्। अर्थात् तत्र पदं पदं भवेदिति नास्ति। इदानीं प्रायः अस्य अर्थः सम्यक् अवगन्तुं शक्यते। यथा वयं सुध्युपास्यः इति दृष्टवन्तः, तत्र अनचि च इति कृतम्, अथवा नायकः इति दृष्टवन्तः, तत्र नै अकः। एकस्य पदस्य मध्ये एव सन्धिः भवितुम् अर्हति, न तु पूर्वम् एकं पदं भवेत् अपरम् एकं पदं भवेत् इति नियमः नास्ति। वर्णाः परस्परं संहितया उच्चार्यन्ते चेत् तत्र व्यत्ययस्य सम्भवः भवति। तच्च कार्यं प्राधान्येन त्रिविधम् इत्युच्यते। आदेशः, आगमः, लोपः। विद्यमानं वर्णम् अपसार्य तस्य स्थाने अन्यः वर्णः भवति चेत् सः आदेशः शत्रुवद् भवति।
विद्यमानानां वर्णानां मध्ये नूतनस्य वर्णस्य उत्पत्तिः पूर्वतनवर्णं वर्णस्य बाधाम् अकृत्वा नूतनः वर्णः योज्यते चेत् सः मित्रवत् आगमः विद्यमानस्य अदर्शनं लोपः इति सामान्यनिर्णयः। तत्र यथा द्वित्वम् अपि दृष्टं, कदाचित् एकस्यैव वर्णस्य द्विः उच्चारणं भवति, तदपि सन्धिकार्यम् इति वक्तुं शक्यते एव, न कश्चित् क्लेशः। प्राधान्येन तु एतानि सन्धिकार्याणि दृश्यन्ते। ततश्च अस्माभिः किं दृष्टम्? व्याकरणसूत्रेषु भिन्नानां विभक्तीनाम् अर्थः कथं ज्ञातव्यः? प्रायेण व्याकरणशास्त्रे प्रथमा, पंचमी, षष्ठी, सप्तमी एतासां विभक्तीनां प्रयोगः भवति। तत्र प्रथमा विभक्तिः कार्यं बोधयति। आदेशः, आगमः, लोपः इति सन्धिसूत्रेषु भवन्ति। अन्यानि अपि कार्याणि, प्रत्ययः अथवा अङ्गकार्यम् इत्यादि यत्किमपि कार्यं यत्र विधीयते प्रथमा विभक्त्या विधीयते। तत् कार्यं कुत्र भवति, कस्य स्थाने भवति इति बोधयितुं षष्ठी विभक्तिः उपयुज्यते। स्थानी यस्य स्थाने आदेशः वा आगमः वा लोपः वा भवति सः स्थानी षष्ठी विभक्त्या बोध्यते। कदा इदं कार्यं भवति इति चेत् तत्र निमित्तं किञ्चित् भवति। तत् निमित्तं पंचमी विभक्त्या बोध्यते चेत् पूर्वं भवति। स्थानिनः पूर्वं तत् निमित्तम् अस्ति चेत् कार्यं सम्भवति। तदेव निमित्तं सप्तमी विभक्त्या बोध्यते चेत् स्थानिनः परं निमित्तं विद्यते चेत् तत् कार्यं भवति। केषुचित् कार्येषु केवलं परनिमित्तं भवति, यथा इको एणचि इत्यत्र। तत्र इकः स्थाने यण् भवति, कदा भवति? अचि परे इत्येव उच्यते। केषुचित् कार्येषु केवलं पूर्वनिमित्तं भवति, यथा अतोभिस ऐस् इत्युक्ते भिस् प्रत्ययस्य स्थाने ऐस् भवति, कदा भवति? पूर्वं अदन्तम् अङ्गमस्ति चेत् भवति। परतः किं भवेत् इति निर्देशः नास्ति। कदाचित् तु उभयं निर्दिश्यते, यथा अनचि च इत्यत्र अचः परस्य यरः द्वे वा स्तः न तु अचि, उभयोः निर्देशः अस्ति। सो इट इस् एनी कॉम्बिनेशन इस् पॉसिबल। तत्र वाक्यरूपेण यदा वदामः तदा पूर्वनिमित्तात् परस्य स्थानिनः स्थाने परनिमित्ते परे इदं कार्यं भवति इत्युच्यते। यथा अचः परस्य यरः स्थाने अनचि परे द्वे भवतः अथवा द्वित्वं भवति इत्यादि विभक्तीनाम् अर्थः अस्माभिः ज्ञातः। विभक्तीनां ज्ञानं तत्र इको एणचि इत्यत्र इकः इत्युक्ते का विभक्तिः इति ज्ञातुम् अभ्यासः अपेक्ष्यते। तत्र चिन्ता मास्तु, बहुभिः एतदुच्यते, मया विभक्तीनां का विभक्तिः इति सम्यक् वक्तुं न शक्यते इति। चिन्ता मास्तु, तत्र यथा यथा वयम् अधिकानि सूत्राणि पठामः तथा तत्र तत्र दृष्ट्वा ज्ञातुं शक्यते। साक्षात् इकः इत्युक्ते तत्र पंचमी अपि भवितुमर्हति, षष्ठी अपि भवितुमर्हति, कदाचित् प्रथमा अपि। अतः व्याख्यानस्य साहाय्यं सर्वदा अपेक्षितं भवति। यथा यथा एकैकं सूत्रं पठामः तस्मिन् सूत्रे विद्यमानानां पदानां का विभक्तिः इति जानन्ति चेत् पर्याप्तम्। You don't have to develop a capacity, given any sutra I will have to tell the vibhakti. अस्माभिः अभ्यासः कृतः, स तु अभ्यासार्थमेव, किन्तु वस्तुतः सूत्रे कस्य पदस्य का विभक्तिः इति यदा सूत्रस्य अध्ययनं क्रियते तदा ज्ञायते. So this is basically a background knowledge to start with studying each individual sutra. Okay. So अयं द्वितीयः खण्डः आसीत् यत्र विभक्तीनाम् अर्थः अस्माभिः दृष्टः। ततः यण् सन्धिः आरब्धः।
अच् सन्धि प्रकरणम् अच् सन्धिषु 7 सन्धयः सन्ति तत्र आदिमं सन्धिद्वयम् यण् सन्धिः अयादि सन्धिश्च अस्माभिः दृष्टः तत्र यण् सन्धि विधायकं सूत्रं किं तस्य कः अर्थः कानि उदाहरणानि इति ज्ञातवन्तः यण् सन्धि विधायकम् एकमेव सूत्रम् इको एणचि इति इकः इति षष्ठी यण् इति प्रथमा अचि इति सप्तमी इकः स्थाने अचि परे यण् आदेशः भवति इति सूत्रार्थः तत्र कस्य इक् वर्णस्य स्थाने कः यण् वर्णः भवति इति ज्ञातुं परिभाषासूत्रमधीतं स्थाने अन्तरतमः प्रसंगे सति सदृशतमः आदेशः भवति तालु स्थानसाम्यात् इकारस्य यकारः ओष्ठस्थानसाम्यात् उकारस्य वकारः मूर्धा इति समानं स्थानमस्ति इत्यतः ऋकारस्य रेफः एवं दन्तस्थानसाम्यात् लकारस्य लकारः आदेशः इति निर्णीतवन्तः तत्र उदाहरणान्यपि दृष्टानि सुधी उपास्यः इत्यत्र ईकारस्य यकारः मधु अरिः मध्वरिः उकारस्य वकारः धातृ अंशः धात्रंशः ऋकारस्य रेफः ल आकृतिः लाकृतिः लकारस्य लकारः अत्र यदस्ति इदानीम् अस्मिन् लघुपरीक्षायां तु विवरणात्मकाः प्रश्नाः न पृच्छ्यन्ते किन्तु सामान्यदृष्ट्या कुत्रापि परीक्षायाम् इको एणचि इति सूत्रस्य विवरणं कर्तव्यं चेत् अत्र यद्यदस्ति तत्सर्वं लेखनीयं भवति So this summary you have to cover everything in your answer in some format. Iko enachi iti sutram lekhaniyam. Sankhya स्मर्यते चेत् लिखन्तु नो चेत् चिन्ता नास्ति तेन सह इकः यण् अचि इति पदत्रयम् एवं चित्ररूपेण प्रदर्श्यते चेत् सम्यक् बहु सम्यक् अवगमनं भवति वाक्येन अपि लेखितुं शक्यते इकः स्थाने अचि परे यण् भवति इति तत्र स्थाने अन्तरतमः इति परिभाषा साहाय्येन स्थाने कः आदेशः इति निर्णयः भवति इति एकं वाक्यं वा लेखनीयं 4 उदाहरणानि निश्चयेन दातव्यानि सूत्रं यदा पश्यामः केवलं सुध्युपास्यः इति उदाहरणं न दातव्यं तत्र इ उ ऋ ल इत्यस्ति चेत् एकैकं वा उदाहरणं तत्र दातव्यं तदा एव उत्तरं पूर्णं भवति अग्रे अग्रिमखण्डे अस्माभिः यण् सन्धेः अनन्तरं केषां कार्याणां सम्भवः अस्ति यण् सन्धिः इत्युक्ते एतावदेव अत्र वस्तुतः समाप्तम् यण् सन्धिविधानम् इको एणचि इति सूत्रं तत्सम्बद्धपरिभाषा तावदेव किन्तु यदा यण् सन्धिः क्रियते तदा अन्येषां केषाञ्चित् कार्याणां सम्भवः अस्ति तस्य प्रदर्शनं क्रियते अत्र ईकारस्य यणादेशे कृते तत्र अनचि च इति सूत्रम् अचः परस्य यरः द्वे वा स्तः न तु अचि अत्र उकारः अच् तस्मात् परस्य धकारस्य यर्वर्णस्य अनचि अग्रे यकारः न अच् अतः द्वित्वं भवति सु ध ध य उपास्यः इति अनचि च इति सूत्रेण धकारस्य द्वित्वं भवति द्वित्वे कृते अत्र ध ध अस्ति सः झष् वर्णः अस्ति अतः झलां झष् झषि इत्यनेन धकारस्य जष्ट्वं भवति प्रथमधकारस्य स्थाने दकारः आदेशः भवति तदा सुध्युपास्यः इति रूपं भवति अनचि च इति यद्वित्वं विधीयते तद् वैकल्पिकम् इट इज नॉट कंपल्सरी इट इज ऑप्शनल अतः यदि द्वित्वं न क्रियते द्वित्वस्य अभावे सुध्युपास्यः इति साक्षात् एकधकारेण सह एकं रूपं भवति इति क्रमशः प्रक्रियालेखनं कथं करणीयम् इत्यपि वयं ज्ञातवन्तः सर्वत्र प्रक्रियायाम् अत्र केवलं सन्धिः अग्रे सुबन्तप्रक्रिया तिङन्तप्रक्रिया कृदन्तप्रक्रिया सर्वत्रापि यत्र क्रमशः सूत्राणां प्रवृत्तिः प्रदर्श्यते अयमेव क्रमः आदौ किं कृतं कार्यं प्रदर्शनीयं ततः कंसयोः किं सूत्रं
तेन सूत्रेण किं कृतम् इति लेखनीयं भवति. So this process, systematic representation of stepwise transformation of any shabda is called prakriya. Prakriya lekhanasya ayam kramaha. पुनः वदामि, अत्र अनचि च झलां झषि इति सर्वत्र कर्तव्यम् इति नास्ति. It is not that everywhere you do iko enachi you have to do these two sutras. तत्र यदि निमित्तमस्ति तर्हि भवति. केवलं लि आकृतिः इत्यस्ति चेत् तत्र यदा सन्धिः क्रियते लाकृतिः तत्र अचः परस्य यरः इति द्वित्वस्य सम्भवः नास्ति. झलां झषि इत्यस्यापि सम्भवः नास्ति. यथा सम्भवं क्रियते इत्येव. So wherever possible, if iko enachi produces a condition in which we can do anachicha, we do anachicha. If on doing anachicha we have the possibility of applying jalam jhashi, we apply. If not, we just stop the prakriya wherever it stops. अग्रिमः खण्डः आसीत्, तत्र यण् सन्धिं कृत्वा अनन्तरं संयोगान्तस्य लोपः इत्यनेन लोपः प्राप्नोति. संयोगान्तस्य लोपः इति पृथक् सूत्रम्. It has nothing to do with iko enachi. It is an independent sutra in the 8th chapter. तेन किमुच्यते, संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्. कुत्रापि पदम् अस्ति चेत्, पदं नाम सुबन्तम् अथवा तिङन्तं, तत्र अन्ते संयोगः द्वयोः तदधिकानां वा हल् वर्णानां संयोगः अस्ति चेत् तत्र अन्त्यस्य हलः लोपः भवति इति अनेन उच्यते. सुध्युपास्यः इत्यत्र यदा यणादेशं कुर्मः तदा सुध्य इत्यत्र धकार यकारयोः संयोगः पदान्ते अस्ति, तर्हि यकारस्य लोपः प्राप्नोति इति आशंका कृता, किन्तु न भवति. किमर्थम्? एकं वार्तिकमस्ति यणः प्रतिषेधो वाच्यः, तेन लोपः निषिध्यते. एतावदेव यण् सन्धि विचारः. So let's go back here. अत्र यण् सन्धि विधायकं सूत्रं किं, तस्य अर्थः, उदाहरणानि ज्ञातानि. यण् सन्धेः अनन्तरं केषां कार्याणां सम्भवः अस्ति इति ज्ञातं. यण् सन्धौ कृते लोपस्य प्राप्तिः कथं भवति, तस्य निवारणं कथं भवति इत्यपि ज्ञातवन्तः. एतावत्तु यण् सन्धि विचारः. अग्रे अयादि सन्धिः भवति. तत्र अयादि सन्धि विधायकं सूत्रम् अस्ति, एचो अयवायावः इति. एचः इति षष्ठी, एचः स्थाने अय् अव् आय् आव्. ऐ आदि, ऐ आदिः येषां ते अयादयः आदेशाः भवन्ति. कदा? अचि परे. अत्र ए ओ ऐ औ इति चत्वारः स्थानिनः, आय् अव् आय् आव् इति चत्वारः आदेशाः यथासङ्ख्यम् अनुदेशः समानाम् इति सूत्रेण समसम्बन्धी विधिः यथासङ्ख्यं भवति इति क्रमशः एकारस्य ऐ, ओकारस्य अव्, ऐकारस्य आय्, औकारस्य आव् इति आदेशः भवति इति ज्ञातवन्तः. तत्र क्रमशः उदाहरणानि: हरे ए हरये, विष्णो ए विष्णवे, नै अकः नायकः, पौ अकः पावकः. अयादिसन्धिं विवृणोत इति यदि प्रश्नः अस्ति तर्हि इदं सर्वं लेखनीयं भवति. अयादिसन्धेः इतोपि अपरं सूत्रं व्याख्यातं लघुकौमुद्यां, वान्तो हि प्रत्यये. यकारादि प्रत्ययः अस्ति चेत् ओकार औकारयोः वान्तः आदेशः, ओकारस्य अवादेशः, औकारस्य आवादेशः भवति. गो यं गव्यं, नौ यं नाव्यम् इति उदाहरणं भवति. तत्रैव एकं वार्तिकमस्ति, अध्वपरिमाणे च इति.
बहु विशिष्टं केवलम् अस्य शब्दस्य गोशब्दाद् युतिशब्दे परे यदि मार्गस्य परिमाणं बोध्यते. If it is used to indicate a measure of distance, ओकारस्य अवादेशः भवति, गव्यूति शब्दः सिद्ध्यति. So these are additional rules for यान्तवान्तादेश सन्धि और अयादि सन्धि. ततः एकं बहु मुख्यं सूत्रं पठितं लोपशाकल्यस्य. इदमपि वस्तुतः एचोयवायावः इत्यनेन साक्षात् सम्बद्धं न, किन्तु यदा यदा वयं पदान्ते एचोयवायावः इति सूत्रेण अयादि आदेशं कुर्मः तदा किं भवति, तत्र पदान्ते यकारः अथवा वकारः भवति, पूर्वम् अकारः अस्त्येव, अय आय अव आव सर्वत्र यकाराद् वकाराद् वा पूर्वम् अवर्णः अस्ति, अग्रे अच्वर्णः अस्ति इत्यतः लोपशाकल्यस्य इति सूत्रस्य प्रवृत्तिः भवति. अवर्णपूर्वयोः पदान्तयोः यवयोः वा लोपः अशिपरे इत्यनेन विकल्पेन यकारस्य वकारस्य वा लोपः भवति. हरे इह एचोयवायावः इत्यनेन अयादेशे कृते हर इह, तत्र यकारस्य लोपे हर इह. एवं विष्णो इह विष्ण इह विष्णविह इति उदाहरणानि भवन्ति. अत्र अत्यन्तं मुख्यः अंशः लोपशाकल्यस्य इत्यनेन यकारस्य वकारस्य वा लोपः यदा क्रियते ततः अत्र गुणसन्धिः वा वृद्धिसन्धिः वा कोऽपि स्वरसन्धिः अग्रे न भवति, पृथक् पृथक् एव स्थापनीयम्. किमर्थम् इत्यस्य उत्तरत्वेन पूर्वत्रासिद्धम् इति सूत्रं दृष्टम्. 8.2.1 अष्टमाध्यायस्य द्वितीयपादे प्रथमम् इदं सूत्रं. तत्र सपादसप्ताध्यायी त्रिपादी इति खण्डद्वयं क्रियते अष्टाध्याय्याः. आदौ सप्ताध्यायाः अष्टमाध्यायस्य प्रथमः पादः सपादसप्ताध्यायी इत्युच्यते. अन्तिमपादत्रयम् अष्टमाध्यायस्य द्वितीय तृतीय चतुर्थपादाः त्रिपादी इत्युच्यन्ते. तत्र सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा. असिद्धा इत्युक्ते अत्र यानि सूत्राणि सन्ति तेषां ज्ञानं सपादसप्ताध्यायी सूत्राणां कृते न भवति. अतः किमपि कोऽपि शब्दः अत्र सपादसप्ताध्यायीस्थसूत्रैः संस्कृतः त्रिपादीं प्रविशति, अत्र किमपि परिवर्तनं भवति चेत् सः पुनः सपादसप्ताध्यायीं प्रवेष्टुं न शक्नोति. So any shabda which is under process, so how does it get processed? It keeps moving from between different sutras. So it goes to sutra 1, it gets some transformation, then it goes to another sutra, it gets a second transformation, and so on. So within the sapada saptadhyayi, it can move freely. Any chapter to any chapter, it can go back and forth and get itself modified, right? So it can go to any shop and get any accessory it wants. But once it comes into Tripadi, it cannot go back. So whatever process happens in the Tripadi remains in the Tripadi. So you cannot go back to the Sapada Saptadhyayi and act further on it. अतएव इदानीं हर एहि इत्यत्र त्रिपाद्यां यदा यकारलोपः क्रियते तदनन्तरं सः शब्दः सपादसप्ताध्यायीं गत्वा आद्गुणः वृद्धिरेचि इत्यादि स्वरसन्धिसूत्राणां साहाय्येन स्वरसन्धिं प्राप्तुं न शक्नोति. So according to the sutras of Swarasandhi, which are all in 6.1, so there is no lopa. They look at the word and they see the yakara or the vakara. Tesham drishtya atra yalopo va valopo va nasti, atah agre swarasandhihi na bhavati. Asya sutrasya aparaha api amshaha asti, tripadyam api purvam prati param shastram asiddham syat. Tripadyam prati sutram api पूर्वत्र असिद्धम iti अधिक्रियते.
तेन किं भवति यत् किमपि सूत्रं गच्छामः ततः अनन्तरं विद्यमानानि सूत्राणि न ज्ञायन्ते. Any sutra in the Tripadi will not recognize the operations done by later sutras of the Tripadi. So practically what it means is when we are trying to apply the sutras of the Tripadi, we have to go in order. First we check if any sutras in 8.2 apply, then move to 8.3, then move to 8.4. So you cannot apply a sutra in 8.4 and come back to apply a sutra in 8.2. इत्यर्थः. अस्य विषये अग्रे यथा यथा गच्छामः विशिष्य हल् सन्धि विषये यदा पश्यामः तदा ज्ञायते. यतोहि सर्वाणि हल् सन्धि सूत्राणि त्रिपाद्यामेव सन्ति. तत्र यदा सूत्राणां प्रवृत्तिः भवति क्रमानुगुणम् एव कर्तव्यम्. We cannot forget the sutra number and apply the sutras in random order. Okay, but more about this particular thing we will know as we move ahead. Idanim tu kimartham lopashakalyasya इत्यनेन यलोपे वलोपे कृते पुनः स्वरसन्धिर् न भवति इति चेत् सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा. स्वरसन्धिसूत्राणि सपादसप्ताध्याय्यां सन्ति. तेषां दृष्ट्या लोपशाकल्यस्य इति सूत्रम् असिद्धं. यलोपः वलोपो वा न दृश्यते, अतः अग्रे सन्धिः न भवति इति उत्तरम्. इत्येतावत् दृष्टम् अस्माभिः अस्मिन् खण्डे. Before I take questions, इतोपि किञ्चित् मया वक्तव्यमस्ति. उक्त्वा अन्ते समयः अस्ति अद्य, अतः प्रश्नाः सन्ति चेत् उत्तरं दास्यामि. You must have noticed that the Laghu Kaumudi does not move in an order. कदाचित् विशिष्य प्रारम्भिकछात्राणां भ्रमः भवति. किमर्थं झटिति अन्यत् किमपि सूत्रम् आगच्छति, पुनः अन्यत् सूत्रम् आगच्छति. तत्तु तस्य अवगमनं बहु मुख्यं भवति. तत्र किमित्युक्ते अष्टाध्यायी कथं गच्छति इति चेत् साक्षात् हाईवे इव गच्छति. तत्र एकं प्रकरणं चेत् तत्र केवलं तत् प्रकरणस्थानि सूत्राणि भवन्ति. यथा तत्र अच् सन्धि प्रकरणम् इति आरब्धं चेत् तत्र क्रमशः केवलम् अच् सन्धि सूत्राणि एव भवन्ति. इको एणचि, तदनन्तरम् एचोयवायावः, वान्तोयि प्रत्यये, धातोः सन्निमित्तस्य इव. यथा वयं सूत्रपारायणं कुर्मः तत्र सर्वाण्यपि केवलम् अच् सन्धि सूत्राणि एव. यावत् पर्यन्तं तत् प्रकरणं न समाप्यते मध्ये अन्यत् किमपि नागच्छति. तत्र लोपः नागच्छति, अन्यद् द्वित्वं नागच्छति, किमपि नागच्छति. किमर्थम् इति चेत् अष्टाध्याय्याः संरचना एव तथा. तत्र अष्टाध्यायी इस् मेंट फॉर representation of knowledge systematically in the most compact form. तत्र महर्षिणा इदानीम् अचि इति आरब्धं चेत् अग्रे एचो यवायावः इत्यत्र पुनः अचि इत्यस्य उपयोगं करोति. पुनः अग्रे एचः अय् अव् आय् आव् आरब्धं चेत् यत्र यत्र अयवायावः भवन्ति तत् तानि सर्वाणि सूत्राणि वदन्ति इति. तत्र केवलम् अच् सन्धि सूत्राणि एव भवन्ति. किन्तु अयमेव प्रक्रियाग्रन्थानां विशेषः. इदानीं वयम् इको एणचि इति पर्यन्तं गन्तुं षष्ठाध्यायः प्रवेष्टव्यः. ततः पूर्वमेव तत्र संज्ञाः परिभाषा सर्वमपि पूर्वमेव दत्तम्. अतः तत्सर्वं जानीमः इति मत्वा एव महर्षिः एवं वदति. किन्तु वयं यदा आरम्भिकस्तरे आदौ यण्सन्धेः अध्ययनं कर्तुम् आरभामहे, इको एणचि इति पश्यामः चेत् किमपि न ज्ञायते. कथं तस्य अर्थः अवगन्तव्यः इति प्रथमं संशयः भवति. इकः यण् अचि इत्यस्ति. यद्यपि कानिचन संज्ञासूत्राणि संज्ञाप्रकरणे अधीतानि, साक्षात् इदानीम् इको एणचि इत्यस्य अर्थः कथं ज्ञातव्यः इति प्रश्नः अस्ति चेत् तत्र एकं डिटूर् भवति. लघुकौमुदी किं करोति? इको एणचि इति सूत्रम् आदौ आनयति. तदनन्तरं किम्? अत्र इकः इत्यस्ति, अचि इत्यस्ति.
इकः इत्युक्ते किम्, अचि इत्युक्ते किम् इति ज्ञातुं तत्र परिभाषासूत्रं दीयते तस्मिन्निति निर्दिष्टे पूर्वस्य. So immediately after इको एणचि he gives तस्मिन्निति निर्दिष्टे पूर्वस्य. किमर्थम्? अचि इत्यस्ति तत्र सप्तमी, कः अर्थः इति बोधयितुं तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा दत्ता. तत्रैव अस्माभिः वस्तुतः तत्र षष्ठी पञ्चमी एतयोः अपि सूत्राणि दृष्टानि. षष्ठी स्थानिनं बोधयति, षष्ठी स्थाने योग इति सूत्रेण. तस्मादित्युत्तरस्य इत्यनेन पञ्चमी विभक्तिः. सो इको एणचि brings in the context of अचि. तदर्थं तत्र तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं तेन व्याख्यातम्. पुनः इदानीं सूत्रार्थः ज्ञातः, किन्तु कस्य इकः कः आदेशः भवति इति ज्ञातुं स्थानेऽन्तरतमः इति परिभाषायाः अपि अपेक्षा भवति. So the order in लघुकौमुदी is इको एणचि तस्मिन्निति निर्दिष्टे पूर्वस्य स्थानेऽन्तरतमः. अनेन किं ज्ञातम्? इको एणचि इति सूत्रस्य विषये ज्ञातम्. किन्तु प्रक्रियाग्रन्थः इति यदा उच्यते तत्र केवलं सूत्रस्य व्याख्यानं प्रधानं न. तत्र कथम् अस्माभिः प्रयोगः क्रियते, what is the form that is used in the language. So to get that form, what is all required, everything is brought in by the author. यथा इको एणचि इत्यनेन यणं कृत्वा बहुभिः विद्वद्भिः तत्र अग्रे द्वित्वं क्रियते. यदि केवलम् एतावदेव उच्यते, वयं यण्सन्धिम् अधीतवन्तः, किन्तु कुत्रापि काव्येषु अथवा भाष्येषु यदा सुध्युपास्यः इति दकारः धकारः द्वयम् अस्ति, बहुत्र उपयुज्यते. तत् पश्यामः चेत् भ्रमः भवति, किमिदम् अत्र यण्सन्धिः कथम्, इदम् अत्र दोषः वा इति. तत्र प्रयोगे द्वित्वसहितः प्रयोगः बहुधा उपयुज्यते इत्यतः तत्र तदपि बोधयति. So everything that comes in the context is brought in by the Kaumudi and the Laghu Kaumudi, that is the style of the text. So he is not trying to teach you only the sutra. If the focus is only on that particular sutra, we study using the Kashika Krama. He goes only that sutra and everything about that sutra. But the order, the purpose of the Kaumudi is to take us to all different kinds of prayogas, which may sometimes involve a series of sutras. Tadarthameva atra king karoti iko enachi iti uktva agre anachicha iti sutram bodhayati. Anachicha iti इको एणचि इत्यनेन सम्बद्धमेव न. It is in no way directly connected to इको एणचि. It just happens to operate after इको एणचि in सुध्युपास्यः. अनचिच इत्यनेन द्वित्वे कृते तत्र जष्ट्वम् अपि करणीयं भवति. सो झलां जष्झषि इति किमर्थम् आगतम्? अनचिच इत्यत्र धकारद्वयं भवति चेत् तस्य तथैव प्रयोगः कर्तुं न शक्यते. You cannot use it as su dh dh y upasyah. You have to convert the dhakara to dakara by jhalam jashchi. So it is a double link. If you don't understand this, you will see jhalam jashchi in the midst of asandhi prakarana, and what is it doing here? It is a hal sandhi. It is not an atsandhi. Kimartham iti chet evam tatra sambandhah bhavati. Ayameva क्रमः तत्र लघुकौमुद्याः सिद्धान्तकौमुद्याश्च किम्, it is one of the strengths. The thing is, he is teaching a lot more than just one sutra. What are the other possibilities that happen in sequence? Because Vyakarana is not one sutra. It is the prayoga. To get to the actual prayoga, you need to perform a series of operations. He is trying to slowly lead us to understand that sequential operation. एवञ्च अत्र किं जातम्? इको एणचि इति सूत्रम् अवगन्तुं तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपन्यासः दत्तः. तत्र सूत्रस्य
बलेन कस्य स्थाने कः आदेशः भवति इति ज्ञातुं स्थानेऽन्तरतमः इति परिभाषा बोधिता। सूत्रेण यणादेशं कृत्वा तदनन्तरं किं कर्तुं शक्यते इति दर्शयितुम् अनचि च झलां झषि इति सूत्रद्वयं बोधितम्। ततश्च किं न कर्तव्यम् इको एणचि इति सूत्रेण यणादेशं कृत्वा संयोगान्तस्य लोपः इति कर्तुं शक्यते वा इति प्रश्नं कृत्वा यणः प्रतिषेधो इति प्रश्नः कृतः। संयोगान्तस्य लोपः इति सूत्रम् इदानीं ज्ञातव्यम्. Only if we understand संयोगान्तस्य लोपः we can see how it can apply to eco energy. संयोगान्तस्य लोपः इति सूत्रस्य अवगमनार्थं तत्र अपरा परिभाषा अपेक्ष्यते अलोन्त्यस्य. अलोन्त्यस्य is also a paribhasha. It is just helping us to understand Sanyoganta Lopa. So once we understand Sanyogantasya Lopaha, can I apply it to eco energy is the question. Na shakyate kimartham tatra nishedhah asti yanah pratishedho vachyah. Evam, these are several different streams which are connected to eco energy. We have to understand each of them properly in context. Okay. एवमेव एवं च इको एणचि इति सूत्रस्य एतावान् प्रपञ्चः. Everything is directly or indirectly related to this. तदनन्तरम् एचोयवायावः इति सूत्रं येन अयादिसन्धिः दीयते. तत्र कस्य कः आदेशः भवति इति ज्ञातुं यथासङ्ख्यमनुदेशः समानम् इति परिभाषा उपस्थापिता. बहुभिः अद्यापि पृष्टमिति मन्ये. Can't we use Yatha Sankhya for eco energy? I have answered it multiple times. You can. It is possible. Eco energy is one of the rare cases where you can use either of them to get at the answer. But Yatha Sankhya Manadesha Samanam is an artificial construct. It depends on the placement within the sutra, which is made by somebody. But Sthanentaratamaha is more intrinsic. It depends on the properties of letters, and we use it much more often in Vyakarana than Yatha Sankhya. Atayeva iko enachi ityatra Sthanentaratamaha ityeva dattam. Anyani api सूक्ष्माणि कारणानि सन्ति, किन्तु इदानीं तु etavata alam. Yes, you can use yatha sankhya manudesha samanam as long as you are doing the correct adesha for the correct letter. It does not matter how you get it. Okay. Atra echoyavayavah ityatra tu sthaneantaratamaha ityanena nirvahah na bhavati. Atayeva tatra yatha sankhya manudesha samanam iti paribhasha eva upayoktavya. ततः कथम् आदेशः इति ज्ञातम्. इदानीम् इदमपि प्रयोगे बहुधा दृश्यते लोपशाकल्यस्य. यत्र पदान्ते अयवायावः आदेशाः भवन्ति तत्र लोपशाकल्यस्य इत्यनेन यकारस्य वकारस्य वा लोपः सम्भवति. लोपं कृत्वा पुनः किमर्थं स्वरसन्धिः न क्रियते इति ज्ञातुम् अग्रे तत्रैव पूर्वत्रा सिद्धम् इति उपन्यस्तम्. Actually, in the Laghu Kaumudi Krama, Lopashakalya and Purvatra Siddham, they come a bit later. Gunasandhim uktva tadanantarameva Lopashakalya Purvatra Siddham iti bodhayati. Kimartham iti chet, when you have hara iha, you don't know technically what is the sandhi you will do there. Ataha tatra ad gunaha ityanena gunasandhim bodhayitva tataha Lopashakalya iti sutram vivriyate. But I felt it fits more here because we are talking about Echoyavayavaha and Lopashakalyasya applies after Echoyavayavaha. It does not apply after Guna. Gunasandhim kritva Lopashakalyasya iti kartum na shakyate. Echoyavayavaha iti yantavanta desham kritva Lopashakalyasya ityanena lopam kritva ततः गुणस्य संभवः अस्ति चेदपि पूर्वत्रा सिद्धम् इति असिद्धत्वात् निवार्यते. सो मद्दृष्ट्या
अस्य सम्बन्धः एचोयवायावः इत्यनेन इव भवेद् इत्यतः मया अधुना एव पाठितं। वस्तुतः लघुकौमुदीं पश्यन्ति चेत् so it is not in that order. So you can see here we have एचोयवायावः यथासङ्ख्यमनुदेशसमानां वान्तो हि प्रत्यये ततः गुणसन्धिः आरभ्यते. So this is all about guna. गुणसन्धेः विषयं समाप्य अत्र लोपशाकल्यस्य पूर्वत्र सिद्धम् इत्युच्यते. किन्तु तत्र यद् उदाहरणं दीयते तत्तु यान्तवान्तदेशसन्धेः एव उदाहरणम्. अतः मया अत्रैव प्रस्तुतम्. ततः अग्रिमं सूत्रमस्ति वान्तो इ प्रत्यये इति. So every time you have to come back and follow the main flow, right? So the main flow we are having is the atsandhis because it is atsandhi prakarana. But we go, we deviate, come back. We take another deviation and we come back and we go again. Right? So we go lopashakalyasya, but the main route we are taking is the sandhis echoyavayavaha vanto yi pratyaye tatraiva vartikam api asti adho parimane cha iti. Right? So etavadeva asmabhihi adhuna adhitam asti. Tatra moolam ekavaram pathamaha tatah prashnanam uttaram dasyami. अत्सन्धि प्रकरणं प्रथमं सूत्रमस्ति इको यणचि इकः स्थाने यण् स्याद् अचि संहितायां विषये इति सूत्रार्थः सुधी उपास्य इति स्थिते. So this is the example सुधी plus उपास्य तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा. सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्. So achi iti saptami uchyate chet aj avyavahita purvasya ikaha. The ik which immediately precedes the ach will get the karya. Sthanen taratamaha prasange sati sadrishatamaha adeshaha syat. Su dh y upasya iti jate. So using both these paribhashas we now apply iko enachi and get to su dh y upasya. ततः अनचि च अचः परस्य यरः द्वे वा स्तः न तु अचि इति सूत्रार्थः. इति धकारस्य द्वित्वेन सु ध ध य उपास्य इति जाते. अत्र सर्वत्र सत्सप्तमी प्रयोगः. सुध्युपास्यः इति यदा भवति ततः इत्यर्थः. So it is all in saptami, which means after we have done this, he is building the sequence of sutras. Jhalam jash jhashi spashtam. Spashtam nama sutrasya arthah prathak datavyah nasti. Jhalam sthane jhashi pare jash adeshah bhavati. Iti purva dhakarasya dakarah. अत्र सुध ध इत्यत्र पूर्वं यः धकारः अस्ति तस्य स्थाने दकारः भवति. संयोगान्तस्य लोपः. संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात्. अलोन्त्यस्य. सो संयोगान्तस्य लोपः इत्यत्र तदन्तस्य लोपः अन्तिमवर्णस्य एव लोपः भवति इति बोधयितुम् इयं परिभाषा षष्ठी निर्दिष्टस्य अन्त्यस्य अल आदेशः स्यात् इति यलोपे प्राप्ते. So by संयोगान्तस्य लोपः it is possible to delete the yakara in सुध्युपास्यः. यणः प्रतिषेधो वाच्यः इति वार्तिकम्. स्पष्टमस्ति यण्वर्णानां संयोगान्तलोपः न भवति. अतः सुध्युपास्यः मध्वरिः धात्रंशः लाकृतिः. So the examples for iko enachi are coming how many sutras? So this is 15. So the examples for iko enachi is actually in 21. Why? Because of this sequence. So he's taking all deviations and finally coming back and telling this is the final form. Echo yavayavah. Echaha kramat ay av ay av ete syuhu achi. यथासंख्यम अनुदेशः समानां समसंबंधी विधिः यथासंख्यं स्यात्. हरये विष्णवे नायकः पावकः इति
कस्य उदाहरणम्? एचोयवायावः इत्यस्य उदाहरणम्। वान्तो इ प्रत्यये यकारादौ प्रत्यये परे ओदौतोः ओकारस्य उकारस्य च अव् आव् एतौ स्तः गव्यं नाव्यम्। अध्वपरिमाणे च इति वार्तिकं गव्यूतिः इति उदाहरणमेव दीयते। तत्र वार्तिकस्य विवरणं न दीयते। गोशब्दात् यूतिशब्दे परे अध्वपरिमाणे वाच्ये अवादेशः भवति इति अस्माभिः ज्ञातव्यम्। अग्रे, as I said, this is 24. Lopashakalyasya is 30. The middle 5 sutras we will see in the next chapter as Gunasandhi. Gunasandhi sambadhani sutrani agrima adhyaye pashyamaha. Lopashakalyasya avarnapurvayoho padantayoho yavayoho lopaha va ashipare पूर्वत्रा सिद्धम्। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम्। हर इह हर इह। So एचोयवायावः followed by लोपशाकल्यस्य and no guna. विष्ण इह विष्णविह. So अत्र एतानि सर्वाणि विस्तृत उत्तराणि वक्तव्यानि। एण् सन्धि विधायकं सूत्रं सोदाहरणं विवृणुत। कथमुत्तरं लेखनीयम् इति मया अधुनैव उक्तम्। बाले इति अब्रवीत्। अत्र कति रूपाणि सम्भवन्ति? So see, there are two sandhis here. One is the yantavantadesha followed by an optional lopa. So there you will get two. Again here there is yan followed by dvitva and jastva. So it is just you can just work it out and see what are the possible forms using the different vikalpa optional sutras. Purvatra siddham sodaharanam varnayata. So sutrasya arthah vaktavyah lopashakalyasya ityasya udaharanam dattva tatra katham lopashakalyasya ityanena yalope krite swarasandhihi na bhavati iti vaktavyam. अयाद्यादेश विधायकानि शास्त्राणि विलिख्य एकैकम् उदाहरणं यच्छत. So it doesn't say one sutra, it says all the shastra. Shastra in general includes both sutra and vartika. So atra त्रीणि सन्ति. एचोयवायावः वान्तो इ प्रत्यये इति सूत्रद्वयम्, अध्वपरिमाणे च इति वार्तिकम्. You have to mention all three and it says one example each. So you have to give the sutra or the vartika, the meaning, and then one example for each. So echoyavayavaha asya sutrasya arthanirnaye kasam samjnanam paribhashanam cha apeksha asti. So what are all the samnyas and paribhashas required for echoyavayavaha? It is not just yatha sankhya manudesha samanam. You have a shashti, so there is shashti sthane yoga. We have studied it in the vibhaktinam arthaha. We also studied achi, saptami. So tasminniti nirdishte purvasya is also required. Then you have h and ach. How did we get h? Tatra, you have to go back to the first chapter. Pratyaharaha asti. प्रत्याहारः आदिरन्त्येन सहेता इति सूत्रेण प्रत्याहारः क्रियते. अतः तत्र प्रत्याहारसूत्रस्यापि अपेक्षा अस्ति. You can also think over if there are any other sutras required. So this is just to understand that for any sutra in Ashtadhyayi, in the background there is actually a lot of support staff which is working. For a single Vidhi Sutra to operate, you will need a lot of samnyas, you will need the paribhashas. For example, here you will need the Samhita Samnya because this is in the Adhikara of Samhitayam. You will need Savarna Grahana because it is Achi is Savarna Grahana. So there is so much of support staff which is working. It is only in the initial cases that we actually appreciate them. Yatha yatha agre pathamaha, they will all become obvious. You will not even think of tasminditi nirdishte purvasya separately, or especially I am sure even by now you would have stopped thinking of the Pratyahara Sutra.
right? Adirantyena saheta. You just look at H and you say, okay, O, I, O. You just look at Acha and say, okay, it is Swaras. But how did we get there? We had to do one whole Samya Prakarana to get there. So it is natural that as we move ahead, we pay more attention to Vidhi Sutras. Vidhi Sutranam eva pramukhyam. Kintu tatra Vidhi Sutrasya artham jnatum tatra karyam kartum prishtabhumika का अस्ति तत्र काः संज्ञाः काः परिभाषाः इति अवगन्तव्यं भवति. सो पदान्ते विद्यमानस्य एचः अयाद्यादेशे कृते सर्वदा लोपशाकल्यस्य इत्यस्य प्रवृत्तिः भवति कथम्? How is it that whenever we do echo yavayavah at padanta, it is possible to do lopashakalyasya? किमर्थम् इति स्ववाक्यैः लेखनीयम्. सो अत्र अहं स्थगयामि. ये प्रश्नाः सन्ति. Okay. Didn't understand answer to question 4. Question 4 is you have to write all sutras or vartikas which can give aya, ava, aya, ava as the adesha and give an example for each. Echo yavayavaha, vantoi pratyaye and adva parimanecha. So there is one more question. After Sutra 6179, we should get 80, but in Laghu Kaumudi, there is 6189. So, as I told, so this is the question. So we have done till, say, Koenachi Echoyavayavaha Vantoi Pratyay. We have actually done only till 79. The next few sutras are not included in Laghu Kaumudi. मया उक्तं लघु कौमुद्याम् अष्टाध्याय्याः सर्वाणि सूत्राणि न दीयन्ते. So there are several sutras that he will skip, but he does go in the order that he next goes to the next main sutra is Adgunaha. The remaining sutras are all minor sutras or minor cases of Echoyavayavaha and a few Adhikara sutras which he doesn't take here. The next sandhi, the main sandhi we see is Adgunaha. So it goes to 6187, which is Adgunaha. Tatra uttarani samskritenaiva lekhaniyani va angla samskritabhyam va iti prashnaha. Preferably samskritam, kintu yadi tatra kleshah asti, tatra angla bhashaya lekhitum shakyate. What is the prathama vibhakti form of sthani? Sthani is prathama vibhakti. स्थानी स्थानिनौ स्थानिनः. स्थानिन् इति नकारान्तः पुल्लिङ्गः प्रथमा विभक्तौ एकवचनम्. परीक्षा विषये केचन प्रश्नाः सन्ति. तत्र केवलं बहुविकल्प प्रश्नाः एव भवन्ति. There will be only multiple choice questions, no descriptive questions for this test. But how the questions will be, you have to study everything that we have studied. So I still haven't prepared the paper, so I don't know. But you already know, like what we have done in the first two tests, it will be very similar to that. So it will be objective. Okay. So if any sutra is later to 821, is it assumed that it is in Tripadi? Yes, any sutra which is in 82, 83 or 84 is Tripadi, is a Tripadi sutra. Can you brief a little more about Yanah Pratishedho Vachyaha? There is nothing to explain there. It just says Sanyogantasya Lopaha does not apply for yan letters. So you cannot remove any yan letter by Sanyogantasya Lopaha. So will there be a written exam anytime later? Yes, definitely there will be. But when and how, I have not yet planned. Yada tatra agacchamaha tada tasya vishaye vakshyami. Somavasare kakshya asti va? Nasti, there is no class on Monday, but we have a class on Sunday to discuss the exercises. After that, there will be test. About the test, the details, I will let you know shortly. If there are a few other questions, I will take a look and I will put up the answers very soon. Okay. Yena akshara samamnayam adhigamya maheshwarat kritsnam vyakaranam proktam tasmai paninaye namaha. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्.